वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गः प्रवर्तमानः अस्ति। अद्य अस्ति 27तमं सत्रम्। पूर्वतने सत्रे वयं सः देशसेवायै स्वात्मानं समर्पितवान् अस्ति इति वाक्यस्य विषये चिन्तनं कृतवन्तः। तत्र स्वशब्दस्य प्रयोगः नावश्यकः। देशसेवायै आत्मानं समर्पितवान् अस्ति इति वक्तुं शक्यते, अथवा सः देशसेवायै स्वं समर्पितवान् इति वक्तुं शक्यते इति निर्णयं कृतवन्तः। ततः अग्रिमाणि वाक्यानि इदानीं परिशीलयामः। शुद्धिकौमुदी पुस्तके पृष्ठसङ्ख्या अस्ति 99। 99तमं पृष्ठं पश्यामः। अग्रिमं वाक्यमस्ति बालेन पठनं लेखनम् इत्यादि कृतम्। बालेन पठनं लेखनम् अपेक्षितं चेत् नृत्यं भोजनम् इत्यादि कृतम् इत्यस्ति। अत्र इत्यादि इति शब्दस्य प्रयोगः कृतः अस्ति। तद्विषये चिन्तनं क्रियमाणमस्ति। इत्यादि इति प्रयोगः न असाधुः, साधुः भवितुम् अर्हति। कथम् इति चेत् इत्यादि इति यः शब्दः अस्ति तस्य विषये विश्लेषणं क्रियमाणमस्ति। इति आदिः यस्य तत् इत्यादि पुल्लिङ्गेपि भवितुम् अर्हति। इति आदिः यस्य सः इत्यादिः स्त्रीलिङ्गेपि इति आदिः यस्याः सा अपि इत्यादिः। नपुंसकलिङ्गे तु इति आदिः यस्य तत् इत्यादि। विशेष्यपदस्य अनुपादानात् नपुंसकता। तत्र इदानीं पठनं लेखनम् इत्यादि कृतम् इत्यत्र इत्यादि इति तु विशेषणं भवति। विशेष्यं किमपि स्वीकृतं नास्ति। यदि विशेष्यं कथितं न भवति तर्हि सामान्ये नपुंसकम् इति नपुंसकलिङ्गस्य स्वीकारः भवति। तस्मात् विशेष्यपदस्य अनुपादानात् नपुंसकता। पुनः एकवचनं जातौ एकवचनं। यद्यपि पठनं लेखनं नृत्यं भोजनम् इत्यादिकम् अस्ति चेदपि जातौ एकवचनम् इति एकवचननिर्देशः कृतः अस्ति। तस्मात् इत्यादि इति सिद्धम्। अथवा कार्यजातादिषु अन्यतमं पदम् अध्याह्रियताम्। अध्याहारः करणीयः। पठनं लेखनं नृत्यं स्नानम् इत्यादि अनन्तरं कार्यजातं। कार्यजातं नाम कार्यसमूहः, बहूनि कार्याणि तेषां समूहः। तादृशं कार्यजातं कृतं। तद् कार्यजातम् इति अध्याहरणेन इत्यादि इत्यस्य एकवचनस्यापि साधुत्वं सिद्धं भवति। अतः कार्यजातादिषु अन्यतमं पदम् अध्याह्रियताम्। तस्मादपि एकवचनत्वसिद्धिः भवति। अतः तेन पठनं लेखनम् इत्यादि कृतम् इत्युक्तं चेत् साधु एव। इत्यादीनि कार्याणि
इत्यादयः क्रियाकलापाः इति कथनेन तु दोषः न भवत्येव, संशयोऽपि न भवति। अत्र तु संशयः भवति, तदर्थं समाधानम् उक्तम् अस्ति। अग्रिमं वाक्यं परिशीलयामः। कश्चन वदन्नस्ति, गृहं निर्मातव्यं, धनं सम्पादनीयम् इत्यादि आशाः मम न सन्ति, इत्यादि आशाः मम न सन्ति इति वाक्यम् अस्ति। अत्र तु पूर्वम् इत्यादि इति कथनम् उत्तममेव इत्युक्तम् आसीत्। इदानीं कथ्यते एवं न प्रयोक्तव्यम्। किं वक्तव्यम्? इत्यादयः आशाः सन्ति इति वक्तव्यम्, अथवा इत्याद्याशाः। इत्यादि शब्देन आशा शब्देन च सह समासं कृत्वा इत्याद्याशाः न सन्ति इति वा प्रयोक्तव्यम्। इत्यादि शब्दः आशायाः विशेषणम्। पूर्वतनवाक्ये इत्यादि शब्दः आशायाः विशेषणम्। आशा शब्दः बहुवचनान्तः अस्ति। इत्यादि आशाः मम न सन्ति तस्मिन् वाक्ये आशा शब्दः बहुवचनान्तः अस्ति। अतः इत्यादि शब्दः अपि बहुवचनान्तः भवेत्। तस्मात् इत्यादयः आशाः इति प्रयोगः। इत्यादयः आशाः उभयत्रापि बहुवचनं। यदि तयोः पदयोः समासः क्रियेत तदा तु इत्याद्याशाः, इत्यादि शब्दस्य आशा शब्दस्य च समासः क्रियते, सन्धिरपि भवति, इत्याद्याशाः इति रूपं सिद्धं भवति। इत्यादि आशाः इत्यत्र तु विभक्तिः न योजिता, न वा समासः कृतः। इत्यादि आशाः, गृहनिर्माणम्, अन्यत् किमपि धनसम्पादनम् इत्यादि आशाः इति वाक्यं यदस्ति तत्र विभक्तिः न योजिता, इत्यादि आशाः इति प्रयोगः कृतः अस्ति। तादृशः प्रयोगः न उचितः। अपदं न प्रयुञ्जीत, प्रातिपदिकमात्रं न प्रयोक्तव्यम् इति हि वैयाकरणोक्तिः। केवलस्य प्रातिपदिकस्य अथवा केवलस्य धातोः वा प्रयोगः न करणीयः। अपदं न प्रयुञ्जीत, यत् पदमस्ति तस्य एव प्रयोगः करणीयः। पदं नाम किमिति चेत् सुप्तिङन्तं पदं, सुबन्तं तिङन्तं द्वयोरपि पदम् इति नाम अस्ति। तादृशं सुबन्तं तिङन्तं वा तद् प्रयोक्तुं शक्यते। यदितोपि पदत्वेन न सिद्धमस्ति, पदात् पूर्वतनी स्थितिः भवति किल, प्रातिपदिकत्वेन तिष्ठति, धातुत्वेन तिष्ठति, तस्य प्रयोगः न करणीयः इति वैयाकरणानां मतम् अस्ति। एकः प्रश्नः भवितुम् अर्हति। सामान्यान् श्रोतॄन् मनसि निधाय अहं वदन् अस्मि। रामः रामो रामाः इति वदामः। रामशब्दस्य प्रातिपदिकं किमिति चेत् राम इति प्रातिपदिकं। तर्हि राम इति न प्रयोक्तव्यम् इति भवान् वदति। भोः राम आगच्छ इति वाक्यं प्रयुज्यते, तत्र केवलं प्रातिपदिकं श्रूयते खलु इति प्रश्नः भवितुम् अर्हति सामान्यानां दृष्ट्या। तत्र संबोधने सुप्रत्ययः प्रथमं योज्यते, आगतस्य अनन्तरं लोपः भवति।
अतः राम इत्यत्र संबोधने राम इति यद्रूपमस्ति तादृशेषु रूपेषु सुबन्तप्रत्ययस्य प्राप्तिः भवति, अनन्तरम् आगतस्य लोपः भवति। तस्मात् कारणात् तद् केवलं प्रातिपदिकम् इति न चिन्तनीयम्। अतः अपदं न प्रयुञ्जीत, केवलस्य प्रातिपदिकस्य वा केवलस्य धातोः वा प्रयोगः न करणीयः। अतः इदानीं प्रकृतवाक्ये केवलम् इत्यादि इत्युच्यते चेत् प्रातिपदिकरूपम् इव अभवत्, इत्यादि अनन्तरम् आशाः। अतः तयोः द्वयोः समासः करणीयः, अथवा प्रथमशब्दे वचनं विभक्त्यादिकमपि योजनीयम्, इत्यादयः बहुवचनं वा प्रयोक्तव्यम्। अपदं न प्रयुञ्जीत, प्रातिपदिकमात्रं न प्रयोक्तव्यम् इति वैयाकरणोक्तिः। इत्यादि इति नपुंसके तु रूपं भवेत्। तर्हि इत्यादि इति पूर्वतनवाक्ये स्मरामः, इत्यादि कृतं, तत्र इत्यादि इत्यस्ति खलु इति वदन्ति चेत् इत्यादि इति तदस्ति, तत्रापि प्रथमं सुप्रत्ययः, अनन्तरं सुपः लोपः, अनन्तरम् इत्यादि इति यदस्ति तद् पदमेव। नपुंसकलिङ्गे इत्यादि इत्येव रूपं भवति। अतः इत्यादि इति नपुंसकलिङ्गे तु रूपं भवेत्, किन्तु तस्य अन्वयः आशापदे भवितुं न अर्हति। अत्र इत्यादि आशाः इत्यस्ति, इत्यादि इति नपुंसकलिङ्गे, आशाः इति स्त्रीलिङ्गे, तद् न युज्यते। अतः इत्यादि इति नपुंसके इत्येवम् उक्त्वा समर्थयितुं यदि प्रयासः क्रियते, एवं क्रियमाणः प्रयासः व्यर्थः एव। अतः निर्णयः कः इति चेत् इत्यादयः आशाः मम न सन्ति इति वा, इत्याद्याशाः मम न सन्ति इति वा वाक्यस्य प्रयोगः करणीयः। अग्रिमं वाक्यं परिशीलयामः। महत् अरण्यमस्ति, दण्डकारण्यं स्यात्, नैमिषारण्यं स्यात्। तस्मिन् अरण्ये विविधाः सस्य प्राणि पक्षिणः सन्ति, भवन्ति क्रियापदमस्ति। अरण्ये विविधाः सस्य प्राणि पक्षिणः भवन्ति। अत्र प्राणिशब्दः अस्थाने, तर्हि किं प्रयोक्तव्यं? पशुशब्दः प्रयोक्तव्यः। किमर्थम् इति चेत् प्राणी नाम प्राणवान्, यस्य प्राणाः सन्ति सः भवति प्राणी। प्राणाः तु मानवानां, पशूनां, पक्षिणाम्, अन्येषां जीविनां च भवन्ति एव। एवं प्राणवन्तः सर्वेपि प्राणिनः भवन्ति। अतः विनोदार्थम् अस्माभिः उच्यते, संस्कृते तु अहं प्राणी एव, मातृभाषायां तु प्राणी इति कथनेन पशुः बुध्यते, संस्कृते तथा नास्ति। वयं सर्वेपि प्राणिनः एव। तस्मात् मानवाः अपि प्राणिनः एव। प्राणिषु अन्यतमाः पशवः। उपर्युक्ते वाक्ये ते पशवः एव निर्देष्टुम् इष्टाः। पूर्वतनं वाक्यमिदस्ति, अरण्ये विविधाः सस्य पशु पक्षिणः भवन्ति। सस्यानि, पशवः, पक्षिणश्च, सर्वेषां मेलनेन समासं कृत्वा तस्य पशुपक्षिणः भवन्ति इति वक्तव्यम्। तस्मात् सस्य पशुपक्षिणः भवन्ति इति प्रयोक्तव्यम्। प्राणिशब्दः अत्र परिहरणीयः, पशुशब्दः स्वीकरणीयः इति तात्पर्यम्।
अग्रिमं वाक्यं शततमं पृष्ठम्। शुद्धिकौमुदी पुस्तके शततमं पृष्ठम्। वाक्यमस्ति भाषाक्षेत्रे संस्कृतस्य महत्त्वं स्थानम् अस्ति। संस्कृतस्य महत्त्वं स्थानम् अस्ति। महत्त्वं स्थानम् इति असाधु। महत्त्वभूतं स्थानम् इति प्रयोगः उचितः। महत्त्वभूतं स्थानम् इति प्रयोगः उचितः। महत्त्वशब्दं विशेषणं कर्तुम् इच्छति वाक्यस्य प्रयोक्ता। यः एतद् वाक्यं वदन् अस्ति संस्कृतस्य महत्त्वं स्थानम् अस्ति इति वाक्यप्रयोगं यः कुर्वन् अस्ति तस्य मनसि आशयः अस्ति महत्त्वम् इति तु संस्कृतस्य विशेषणं भवतु इति वक्तुम् इच्छति सः। महत्त्वशब्दं विशेषणं कर्तुम् इच्छति वाक्यस्य प्रयोक्ता। विशेषणं धर्मीपरं चेदेव विशेष्येण समानविभक्तिकतया अन्वयं प्राप्नोति। द्वयोरपि समानविभक्तिकत्वमपि अपेक्षितम्। महत्त्वम् इत्येतत् धर्मपरम् अस्ति। महतः भावः महत्त्वं, तस्य भावस्त्वतलौ महतः भावः महत्त्वम्। एवं धर्मपरः शब्दः सामानाधिकरण्येन स्थानशब्देन अन्वयं प्राप्तुं नार्हति। धर्मीपरत्वम् अस्ति चेत् युज्यते तावदेव। अतः महत्त्वभूतशब्दः प्रयोक्तव्यः। स च धर्मीपरः भवति। महत्त्वभूतम् इति वदामश्चेत् सः शब्दः धर्मीपरः भवति। सः विशेषणत्वेन विशेष्येण सह अन्वयं प्राप्तुम् अर्हति। तस्मात् महत्त्वभूतं स्थानम् इति प्रयोगः साधुः भवति। अथवा संस्कृतस्य महत् स्थानम् अस्ति तावतापि पर्याप्तिः भवति। भाषाक्षेत्रे संस्कृतस्य महत् स्थानम् अस्ति, पर्याप्तम्। महत्त्वशब्दस्य प्रयोगः यदि क्रियते महत्त्वपूर्णं स्थानमस्ति, महत्त्वभूतं स्थानमस्ति, तथा अन्यत् किञ्चित् योजनीयं भवति महत्त्वशब्देन सह। अग्रिमं वाक्यं परिशीलयामः। निरुद्योगः भारतस्य ज्वलन्त समस्या अस्ति। काश्चन समस्याः भवन्ति, आगत्य देशमेव ज्वालयति। तादृशी काचित् समस्या, यथा इदानीं काचित् समस्या आगता अस्ति, तथा उद्योगराहित्यं निरुद्योगः इत्यपि काचित् समस्या अस्ति। सा देशं ज्वालयति। वाक्यप्रयोगकर्ता वदन् अस्ति निरुद्योगः भारतस्य ज्वलन्त समस्या अस्ति। मातृभाषासु एतादृशः प्रयोगः बहुधा क्रियते। निरुद्योगः अस्माकं देशस्य ज्वलन्त समस्या। ज्वलन्त समस्या इति अपशब्दः। महती समस्या इति वक्तव्यं। मार्गान्तरेण वा प्रयोगः करणीयः। निरुद्योगः देशस्य महती समस्या अस्ति, अपरिहार्या समस्या अस्ति, अतीव क्लेशदायिनी समस्या अस्ति। एवं प्रकारान्तरेण उच्यताम्।
ज्वलच्छब्दः परिह्रियताम् इति वदति ग्रन्थकारः। किमर्थम् इति चेत् ज्वलन्ती समस्या इति स्थिते पूर्वोत्तरपदयोः विभक्तिलोपे पुंवद्भावे समस्तपदात् पुनः सुबुत्पत्तौ ज्वलत्समस्या इति रूपम्। समासप्रक्रियां वयं जानीमः। यदा द्वयोः शब्दयोः समासः भवति सुप् प्रत्ययः यः भवति तस्य सुपः लोपः भवति। अनन्तरं प्रातिपदिकयोरेव मेलनं भवति, समासः भवति। तदनन्तरं पुनः सुबुत्पत्तिः भवति। तज्ज्वलन्ती समस्या अनयोर्मध्ये सुप् गतं चेत् ज्वलत् समस्या इति सिद्धं भवति इति रूपं भवितुम् अर्हति। किन्तु ज्वलन्तः इति तु पुंसि प्रथमा बहुवचनान्तं रूपं। ज्वलन्त समस्या, निरुद्योगः भारतस्य ज्वलन्त समस्या इत्यस्ति किल। तत्र ज्वलन्त इति यत् प्रयुक्तमस्ति इति वक्तव्यमेव। ज्वलन् ज्वलन्तौ ज्वलन्तः, ज्वलन्त इति बहुवचन रूपं विसर्गसहितं तत्, प्रथमा बहुवचनान्तं तत्। तेन सह समासं कृत्वा ज्वलन्त समस्या इति वदामि चेत् तथा कथयितुं मम अधिकारः नास्ति। समासे तु विभक्त्यन्तानि रूपाणि पूर्वपदत्वेन न दृश्यन्ते। अलुक् समासात् ऋते केषुचिदेव समासेषु पूर्वपदेपि विभक्तिः श्रूयते। यथा इदानीं वनेचरः इति शब्दः अस्ति। वनशब्दः अस्ति, नपुंसकलिङ्गे वने इति रूपं भवति, सप्तमी एकवचनं वनेचरः इत्यस्ति। तादृशेषु प्रसंगेषु पूर्वतनशब्देपि विभक्तिः श्रूयते, किन्तु केषुचित् एव तत्। अन्यथा तु पूर्वपदानां प्रातिपदिकरूपेण एव स्थितिः भवति। तस्मात् कारणात् ज्वलत् समस्या इति वक्तव्यम् अभवत्। एवं कथमपि साधयामः इति चिन्तयन्तु। ज्वलत् समस्या तर्हि निरुद्योगः भारतस्य ज्वलत् समस्या इति अहं वक्तुम् इच्छामि चेत् ग्रन्थकारः अग्रे वदति ज्वलत् समस्या इति रूपं तु भवति, न हि समस्या ज्वलति। इदानीं ज्वलन्ती समस्या इत्येव वदन्नस्ति इति चिन्तयामः। ज्वलन्ती समस्या, ज्वलत् समस्या इति वदति। ज्वलत् समस्या इत्यस्य विग्रहवाक्यं यदि उच्यते ज्वलन्ती समस्या इत्यभवत्। ज्वलन्ती इति विशेषणं, समस्या इति विशेष्यं सिद्धम् अभवत्। किन्तु समस्या वस्तुतः न ज्वलति। ज्वलन्ती ज्वाला वक्तुं शक्यते, ज्वलज्वाला तादृशशब्दप्रयोगः अस्ति। ज्वलदग्निः, अग्निः ज्वलति तज्ज्वलदग्निः, तादृशाः प्रयोगाः भवितुमर्हन्ति। ज्वलन् अनलः, ज्वलदनलः, तादृशाः प्रयोगाः भवितुमर्हन्ति। न हि समस्या ज्वलति, सा हि अस्मान् ज्वालयति। या ज्वलति सा क्षीयते। क्षयार्थ ज्ञापकात् विशेषणात् समस्यायाः उग्रता न अनुभवगोचरतां याति। समस्यायाः उग्रता एव वक्त्रा ज्ञापयितुम् इष्टा। किमर्थं ज्वलत् शब्दस्य प्रयोगं कर्तुम् इच्छति? समस्यायाः उग्रतां स्मारयितुम् इच्छति, तदर्थं। तस्मात् महती समस्या इति प्रयोगः एव
वरम् अथवा भङ्ग्यन्तरेण प्रयोगः अपि भवितुमर्हति। अतः ज्वलन्तसमस्या तु इति तु प्रयोगः न करणीयः। ज्वलन्ती समस्या इति वदन्ति चेदपि समस्या एव न ज्वलति, अतः तथा प्रयोगः अपि न तथा उचितः। भवान् तथा न समस्यायाः एव अग्नेः रूपत्वम् अहं मनसि कल्पयित्वा वदामि इति वदति चेत् कष्टेन साधनीयं भवति। अतः ज्वलन्ती समस्या इति ज्वलत् समस्या इति वा प्रयोगः परिहर्तव्यः। महती समस्या एवं प्रयोगः वरम्। अग्रिमं वाक्यमस्ति, पूजा समये अर्चकेन आरतिः कृता। पूजा क्रियते, नैवेद्यादिकम् अर्प्यते, अन्ते आरतिः क्रियते। पूजा समये अर्चकेन आरतिः कृता। आरतिः इति प्रयोगः अनुचितः। आरतिः इति प्रयोगः अनुचितः। तर्हि किं प्रयोक्तव्यं? नीराजनम् इति प्रयोक्तव्यम्। नीराजनम् इति शब्दः अस्मिन् अर्थे अत्यन्तं प्रसिद्धः अस्ति। मङ्गलनीराजनं समर्पयामि, एवं नीराजनशब्दस्य प्रयोगः उचितः। तर्हि आरति शब्दः नास्ति वा इति पृच्छ्यते चेत् आरतिपदस्य विश्रान्तिः, विरामः, निवृत्तिः इत्यादयः अर्थाः वर्णिताः कोशकारैः। नीराजनार्थः केनापि न वर्णितः। तस्मात् आरतिः इति प्रयोगः अस्थाने। नीराजनम् इति प्रयोगः एव उचितः। केचन आरतिशब्दस्य साम्यं चिन्तयन्तः आरार्तिकम्, आरात्रिकम्, आरार्तिक्यम् इत्यादीनि पदानि प्रयुञ्जते। कुत्रचित् श्लोकेपि आरार्तिक्यम् इति शब्दस्य प्रयोगः अस्ति। तेषां साधुत्वकथनप्रकारः तु अस्माभिः न ज्ञायते, ग्रन्थकारः वदति। अतः तेषां परिहारः अपि वरमेव इति भाति। यथा मया उक्तं, कुत्रचित् श्लोकेपि आरार्तिक्यशब्दस्य प्रयोगः अस्ति। कुत्रापि कोशकारैः प्रामाण्यं दर्शितम् अस्ति चेत्, समर्थनं कृतम् अस्ति चेत् प्रयोक्तुं शक्नुयाम। किन्तु अस्माभिः यत् परिशीलितं तत्र तु तद् न प्राप्तम् इति वदति ग्रन्थकारः। अग्रिमं वाक्यमस्ति, देहलीनगरे मया गान्धिसमाधिः दृष्टा। गान्धिसमाधिः दृष्टा। गान्धिसमाधिः दृष्टा इति प्रयोगः अशुद्धः। किं वक्तव्यं तर्हि? गान्धिस्मारकं दृष्टम् इति प्रयोक्तव्यं। समाधिः न स्मारकम् इति शब्दस्य प्रयोगः करणीयः। किमर्थम् इति चेत्, प्रसिद्धस्य कस्यचित् पुरुषस्य दिवङ्गतेः अनन्तरं तस्य स्मरणाय किञ्चन स्मारकं निर्मीयते। प्रादेशिकभाषासु तस्य समाधिः इति नाम अस्ति। गान्धी समाधिः, चन्द्रशेखर आजाद समाधिः। प्रान्तीयभाषासु तथा प्रयोगः अस्ति।
संस्कृतभाषायां तु स्मारकम् इति उच्यते, न तु समाधिः। तर्हि समाधिशब्दः संस्कृते नास्ति किम्? अस्ति एव, प्रसिद्धः सः शब्दः। समाधिपदं योगशास्त्रीयं पारिभाषिकं पदम्। एकाग्रतया मनसः स्थापनरूपः, ध्येयमात्र स्मरणरूपः ध्यानविशेषः समाधिः इति उच्यते। सः समाधिस्थितिं प्राप्तवान् अस्ति इत्युक्ते सः एकाग्रचित्ततया ध्यानं कुर्वन् अस्ति, काञ्चित् स्थितिं प्राप्तवान् अस्ति, सा स्थितिः। समाधिः अन्यः, स्मारकं शवस्थानं वा अन्यत्। कस्यचित् जनस्य स्मृतिः रक्षिता भवतु इति कारणतः यत् निर्मीयते शवस्थाने तदुच्यते स्मारकम्। समाधिः भिन्नः, स्मारकं तु भिन्नमेव। तयोः अभेदेन व्यवहारः नास्ति। अन्यच्च समाधि शब्दः पुंसि। पूर्वतनवाक्यं यदि स्मरामः, देहली नगरे मया गान्धी समाधिः दृष्टा इति वाक्यप्रयोगः कृतः अस्ति। दृष्टा इति स्त्रीलिङ्गशब्दस्य प्रयोगः कृतः अस्ति। समाधिशब्दः पुंसि, अतः समाधिः दृष्टा इति प्रयोगः अनुचितः। गान्धी समाधिः इत्यपि अस्मिन् अर्थे प्रयोगः न उचितः इत्येव उक्तमस्ति। समाधिः दृष्टः इति पुंसि प्रयोक्तव्यम्। तर्हि अपि समाधिः इति तु काचित् ध्यानस्थितिः अस्ति, तस्याः दर्शनमपि कदाचित् क्लेशाय, अतः समाधिः दृश्यते इति प्रयोगः अपि न तथा उचितः। अतः समाधिस्थाने स्मारकशब्दस्य प्रयोगः करणीयः। गान्धीस्मारकं मया दृष्टं, तथा प्रयोगः वरम्। अग्रिमं वाक्यमस्ति, शिष्येण गुरवे गुरुदक्षिणा दत्ता। शिष्येण गुरवे गुरुदक्षिणा दत्ता। गुरवे गुरुदक्षिणा दत्ता इति कथनापेक्षया गुरवे दक्षिणा दत्ता इति प्रयोगः उचितः। गुरवे गुरुदक्षिणा न, गुरवे दक्षिणा दत्ता इति प्रयोगः उचितः। गुरवे या दक्षिणा दीयते सा उच्यते गुरुदक्षिणा इति। धनं स्यात्, अन्यत् किञ्चित् स्यात्, पुरातनकाले तु धेनवः दीयन्ते स्म। एवं दक्षिणारूपेण गुरवे यत् दीयते सा भवति गुरुदक्षिणा। पुनः अत्र ग्रन्थे अत्र गुरुदक्षिणा शब्दस्य उपरि नक्षत्रं किञ्चित् चिह्नितम् अस्ति। अधः वाक्यं लिखितमस्ति टिप्पण्यां, पादटिप्पण्यां। गुरुदक्षिणा इत्यत्र गुरोः दक्षिणा इति षष्ठी तत्पुरुषसमासः। बहवः अत्र गुरवे दक्षिणा, गुरुदक्षिणा इति विग्रहवाक्यं श्रावयन्ति। गुरुदक्षिणा समस्तं पदं। विग्रहवाक्यं किमिति चेत् गुरवे दक्षिणा गुरुदक्षिणा इति वदन्ति। गुरवे दक्षिणा इति चतुर्थी तत्पुरुषः न। तर्हि गुरोः दक्षिणा गुरुदक्षिणा। गुरवे दक्षिणा इति किमर्थं न वक्तव्यम् इति चेत् तद्विधायकं सूत्रं नास्ति। गुरवे दक्षिणा
गुरुदक्षिणा गुरवे दक्षिणा इति विग्रहवाक्यं वक्तुम् अपेक्षितं सूत्रं नास्ति। गुरवे दक्षिणा गुरुदक्षिणा इति समासं कर्तुं समासविधायकं सूत्रं किमपि उक्तं नास्ति। तस्मात् कारणात् गुरुदक्षिणा शब्दस्य विग्रहवाक्यं यदा उच्यते गुरोः दक्षिणा गुरुदक्षिणा इत्येव वक्तव्यं भवति। एतस्मिन् वाक्ये पूर्वतनवाक्ये गुरवे गुरुदक्षिणा दत्ता इति वाक्ये गुरुशब्दः द्विवारम् उपात्तः दृश्यते। गुरवे गुरुदक्षिणा गुरुशब्दस्य द्विवारम् उपादानं कृतं दृश्यते। तत् अनुचितम्। गुरवे दक्षिणा दत्ता इति आनुपूर्वी एव शोभते। वयं शोभनं प्रयोगं कर्तुम् इच्छामः, अतः एव गुरवे दक्षिणा दत्ता इत्येव प्रयोगं कुर्मः चेत् सः प्रयोगः शोभते। एवमेव अन्येपि प्रयोगाः क्रियमाणाः श्रूयन्ते। कथम् इति चेत् ग्रामस्य ग्रामाधिकारी, ग्रामस्य ग्रामदेवता। संस्कृतभारत्याः कार्यालयः अस्ति। एषः अस्माकं कार्यालयस्य कार्यालयप्रमुखः। गृहमस्ति, गृहस्य गृहस्वामी अथवा गृहस्य गृहरक्षकः। एवमेव देवस्य देवालयः। भगवान् विष्णुः देवः, तस्य देवस्य एषः देवालयः। ग्रन्थस्य ग्रन्थपरिचयः। राशेः राश्यधिपतिः। राज्ञः राजकुमारः। एवं बहवः प्रयोगाः क्रियमाणाः श्रूयन्ते। इत्यादयः प्रयोगाः अपि अनुचिताः, शोभनाः प्रयोगाः न। एकस्यैव शब्दस्य द्विवारम् उपादानं नावश्यकम्। समानार्थकौ उभौ शब्दौ, एकः षष्ट्यन्तः अपरः समासान्तर्गतः अस्ति। देवस्य देवालयः, देवस्य इत्यत्र साक्षात् षष्ठीभक्ति अस्ति। पुनः देवालयः इति यः शब्दः अस्ति समस्तं पदं तत्, तत्र समासान्तर्गतः पुनः देवशब्दः अस्ति। अतः एकः षष्ट्यन्तः अपरः समासाङ्गभूतः अस्ति। अतः समाने वाक्ये द्वयोः प्रयोगः न तथा शोभनः, तथा प्रयोगः न करणीयः। अतः एतेषु प्रसङ्गेषु किं वक्तव्यम्? एषः जनः अस्माकं ग्रामस्य अधिकारी अस्ति, अथवा एषा अस्माकं ग्रामस्य देवता। गोविन्दः अस्माकं कार्यालयस्य प्रमुखः, अथवा गोविन्दः अस्माकं कार्यालये प्रमुखः। एषः चन्द्रशेखरः गृहस्य स्वामी, अथवा सः गृहस्वामी अस्ति, गृहरक्षकः अस्ति। भगवतः विष्णोः देवालयः, ग्रन्थस्य ग्रन्थपरिचयः न। अहं कस्यचित् ग्रन्थस्य परिचयं कारयामि, अहं ग्रन्थपरिचयं कारयामि तावदेव वदामि। अथवा अहं शुद्धिकौमुदी नामकस्य ग्रन्थस्य परिचयं कारयामि। राशेः राश्यधिपतिः न, कर्कटकराशेः अधिपतिः। एवमेव राज्ञः राजकुमारः नास्ति, राज्ञः कुमारः अथवा राजकुमारः। श्रीरामः अयोध्यायाः राजकुमारः, श्रीरामः अयोध्यायाः राज्ञः राजकुमारः इति न वक्तव्यम्। एकस्य शब्दस्य एकवारमेव प्रयोगः।
अग्रिमं वाक्यं परिशीलयामः। शुद्धिकौमुदी पुस्तके 2100तमं पृष्ठम्। एतस्मात् मम बहु खेदः जातः। गुरौ बहु श्रद्धा अस्य तस्य। अत्र वाक्यद्वयेपि बहु शब्दः प्रयुक्तः अस्ति। बहु खेदः, बहु श्रद्धा, बहु शब्दः प्रयुक्तः अस्ति। आधिक्यार्थे सः अत्र प्रयुक्तः। मम बहु खेदः जातः। सः किं वक्तुम् इच्छति? तस्य खेदस्य आधिक्यं ज्ञापयितुं सः इच्छति। द्वितीयवाक्ये तस्य गुरौ बहु श्रद्धा, महती श्रद्धा अस्ति। श्रद्धायाम् आधिक्यं सः वक्तुम् इच्छति। एवं वाक्यप्रयोगः कृतः अस्ति। बहुशब्दप्रयोगे न दोषः। आधिक्यम् इति ज्ञापयितुम् अत्र बहुशब्दस्य यः प्रयोगः कृतः अस्ति सः न दोषाय। तथापि किन्तु तत्र संस्कृतत्वं सौन्दर्यं वा न्यूनम् अस्ति। सुन्दरः प्रयोगः इति वक्तुं न शक्यते। सुसंस्कृतः प्रयोगः इति वक्तुं न शक्यते। एतादृशे अवसरे महच्छब्दः प्रयुज्यते संस्कृतक्षेत्रे। तस्मात् किं वक्तव्यं? महान् खेदः, महती श्रद्धा इत्येवं प्रयोगः शोभते। एवं प्रयोगः क्रियते चेत् शोभा अधिका, शोभते। महच्छब्दः अन्यासु भाषासु एतेन प्रकारेण न प्रयुज्यते। संस्कृते तो महान् तस्य प्रयोगप्रसरः। केचन प्रयोगाः यथा दर्श्यन्ते। महत् दुःखं, महान् आनन्दः, महती निद्रा, महान् सम्मर्दः, महती वेदना, महत् आश्चर्यं, महान् आदरः, महान्, महती असूया, महान् कोपः, महान् उत्कर्षः। एवं सर्वत्रापि महच्छब्दस्य प्रयोगस्य अवसरः अस्ति। महच्छब्दस्य प्रयोगः शोभते। यदि विशेष्यं किञ्चित् नपुंसकलिङ्गं भवति महत् इत्यपि वक्तुं शक्यते। महत् तपः, महान्, महती, महत् इति वयं प्रयोक्तुं शक्नुमः। न अहं तत्र सर्वत्रापि बहुशब्दस्यैव प्रयोगं कर्तुम् इच्छामि इति कश्चन वदति चेत् साधयितुं शक्यते, तत्र दोषः नास्ति, किन्तु महती शोभा तत्र नास्ति। एवं प्रयोगः क्रियते चेदेव एषः प्रयोगः शोभनः प्रयोगः इति ग्रन्थकारस्य आशयः। तस्मिन् पृष्ठे अन्तिमं वाक्यं। ह्यः मम मित्रम् आगतवान् आसीत्। मम मित्रम् आगतवान् आसीत्। मित्रम् आगतवान् इति वाक्यम् अशुद्धम्। मित्रम् आगतवत् इति प्रयोक्तव्यम्। सखा आगतवान्, सखी आगतवती, मित्रम् आगतवत्, आगतवत् इति प्रयोक्तव्यम्। किमर्थम् इति चेत् मित्रशब्दः नपुंसके, आगतवान् इति तु पुंसि। आगतवत् शब्दस्य पुंस्त्वम् अत्र न संगच्छते। मित्रशब्दस्य नपुंसकत्वात्
आगतवच्छब्दस्यापि नपुंसकता एव स्यात्। अतः मित्रम् आगतवत् इत्येव प्रयोक्तव्यम्। किन्तु पुनः ग्रन्थकारः वदति मम मित्रं रमेशः आगतवान् इति यदि वाक्यप्रयोगः भवति तन्नाम रमेशपदस्य मध्ये निवेशः यदि क्रियते तर्हि आगतवान् इति पुल्लिङ्गप्रयोगः संगच्छते एव। केवलं मम मित्रम् आगतवान् इति कथनं न तथा उचितं। मम मित्रं रमेशः, गोविन्दः, मुकुन्दः आगतवान् तथा अस्ति चेत् युज्यते। मित्रशब्दः विशेषणं सत् गौणतां भजते। मम मित्रं रमेशः आगतवान्, मित्रम् इति शब्दः विशेषणं भवति, तस्य गौणत्वं विशेष्यस्य प्राधान्यं भवति। मम मित्रं रमेशः आगतवान्, रमेश शब्दस्यैव प्राधान्यं भवति। तस्य पुंस्त्वात् आगतवत् शब्दस्यापि पुंस्त्वं युज्यते एव। अहं चिन्तयामि बहूनां मुखात् एतद् वाक्यं श्रूयते। अत्रापि वयं यथा पूर्वम् अध्याहारः क्रियताम्, अध्याहारेण साधुत्वम् इति पूर्वमुक्तमस्ति, एतादृशवाक्यं यदि वदामः, मम मित्रम् अस्ति, तस्य नाम मधुसूदनः इति, सः आगतवान्, अहं वदति मम मित्रम् आगतवान् इति वदामि। यस्य विषये वक्तुम् इच्छति सः नाम तद्वाचकः शब्दः मध्ये निवेश्यताम्। अध्याहारः क्रियते मया, अध्याहारकरणेन मम मित्रम् आगतवान् इत्यत्रापि साधुत्वं साधयितुं शक्यते। अतः एतद्विषये बहु चिन्तनीयं नास्ति इति मम भासते। एतावदुक्त्वा अद्यतनं पाठनं समापयामि। नमो नमः।